कुर्वन्तु बहु सम्यक् अस्ति भोजनं बहु सम्यक् अस्ति क्रीडाः बहु सम्यक् अस्ति स्नेहसम्बन्धः बहु सम्यक् अस्ति शिक्षक बोधना बहु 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 सम्यक् अस्ति कृपाल महोदय संभाषण बहु सम्यक् मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे भारत मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरं जन्मभूरियं वीरवराणां त्यागदनानां वीराणां मातृभूमये लोकहिताय च मातृभूमये लोकहिताय च नित्यसमर्पितचित्तानां जितक्रोधानां कृतकृत्यानां जितक्रोधानां कृतकृत्यानां वित्तं तृणवदृष्टवताम् मातृसेवना धर्मजीवने साधकतामानीतवताम् वन्दे भारत मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरं ग्रामे ग्रामे कर्मदेशिका तत्त्ववेदिनो धर्मरता अर्धसञ्चया त्यागहेतुको अर्धसञ्चया त्यागहेतुको धर्मसम्मतः कामय्या नश्वर बुद्धि क्षण परिवर्तिनि नश्वर बुद्धि क्षण परिवर्तिनि काले आत्मन्याकरति चापि यत्र हि स्वस्य जन्मना धन्यमन्यतमात्मानां वन्दे भारत मातरं वद भारत वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरं ददातु अल्पः किमपि खादतु अहं वैद्यशास्त्रमे उदयम् अल्पाहारः इड्ली अहं 100 इड्ली खादितवान् अहम् औषधं ददातु शीघ्रं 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 शीघ्रम् आगच्छतु कथं किमपि शीघ्रं शीघ्रम् आगच्छतु मम गृहे सायङ्काले वडः अस्ति अहं सायङ्काले 100 वडा खादितवती शीघ्रं शीघ्रम् आगच्छति प्रातःकाले आगच्छतु 10 रूप्यकाणि ददातु धन्यवादः
बहु सम्यक् कृतवती किल? धन्यवादः। किमर्थम् आगच्छति? अद्य सायङ्काले शिशुमन्दिरपाठशाले संस्कृतशिबिरमस्ति। भवतः कुटुम्बसभ्यः आगच्छतु। मम न आगच्छतु, मम पुत्रिका आगच्छतु। पुत्रिका आगच्छतु। संस्कृतं किमर्थं? संस्कृतेन संस्कारं कथं भवति? चषकेन जलम् आवश्यकं। जलेन जलं न ददाति। कथं ददामि? चषकेन जलं न आवश्यकं, संस्कृतेन संस्कारं न आवश्यकं। न आगच्छति तदा संस्कृतेन विना संस्कारं न आगच्छति। या देवी सर्वदेश वित्तीय त्रिप्रेम संसेता नमस्ते नमस्ते नमो नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्ते कावेरी जलस्मै साम्मे गुरु सभाये नमः। भाषायां पठामि। अहम् अत्र 10 दिनादारभ्य आगच्छामि। अत्र महदानन्दः सञ्जातः। अत्र भारतीयसंस्कृतिः किमिति ज्ञातम्। अत्र निर्वहणम् अथैव अध्यापकम् अतीव सम्यक् अस्ति। संस्कृतभारती संस्थायाः मम शुभाशयाः नमस्काराः। आगामि शिबिरे अहम् अत्रे नमस्कारः। मम नाम సంస్కృత భారతి వాళ్ళు మీకు ఇచ్చిన ఈ శిక్షణతోటి ఇంటికి వెళ్ళి మళ్ళీ మీ ప్రాక్టీస్ అభివృద్ధి చేసుకుంటారని ఆశిస్తున్నాను. నేను కూడా వచ్చే సంవత్సరం వచ్చి మీతో పాటు పార్టిసిపేట్ చేసి సంస్కృతంలోనే మాట్లాడతాను. आदर्श शिबिरस्य समारोह कार्यक्रमं वयम् एतावत् पर्यन्तं दृष्टवन्तः। नाम केवलं 10 दिनेषु घण्टाद्वयं यावत् संस्कृतस्य शिक्षणं प्राप्य सभायाः उपरि आगत्य संस्कृतेन द्वित्राणि वाक्यानि वदन्तः वयं नाटकानि दृष्टवन्तः, गीतानि गीतवन्तः। भवन्तः सर्वेपि प्रायः दृष्टवन्तः एव। नाम संस्कृतेन सर्वं साध्यम्। अस्माकं संस्कृतभारत्याः प्रधानलक्ष्यम् एकमेव अस्ति, सम्भाषणं सम्भाषणं सम्भाषणं। संस्कृतेन नाटकानि भवन्तु, संस्कृतेन गीतानि भवन्तु, सर्वं विश्वमपि अस्माकं सर्वेषामपि गृहाणि अपि संस्कृतमयं भवतु। वयं संस्कृतसम्भाषणमयं जगत् पश्यामः, विश्वं पश्यामः। नित्यं निरन्तरं नैरन्तर्यरूपेण यत्र यत्र वयं गच्छामः संस्कृतेन एव सम्भाषणं कुर्मः। तद् संस्कृतभारत्याः जयं लक्ष्यं प्रधानभूमिका अपि अस्ति। अतः वयं जीवने कदापि न विस्मरामः संस्कृतसम्भाषणं। किं न विस्मरामः?
नित्यं संस्कृतेनैव अहं सम्भाषणं करोमि इति अत्र वयं प्रमाणं कुर्मः एकं ध्येयं स्वीकृत्य लक्ष्यं स्वीकृत्य वयं सम्भाषणं कुर्मः अन्यानपि सम्भाषणं कारयामः एतत् लक्ष्यं स्वीकृत्य वयं